గిరి సార్ ఒక రోడ్ తీసుకున్నాక వదిలే నాకు సైడ్ ఓకే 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 भगवान् वेङ्कटेव दैवतन्नः श्री श्रीनिवासः परमं धर्मः श्री श्री परमागतिर्नः तत्राद्ये भाग्यलक्ष्मी पावलके वीरलक्ष्मी हृदयदरधिरे बोधकारुण्यलक्ष्मी खट्टाग्रे शौर्यलक्ष्मी निखिल गुणगणाडम्बरे कीर्तिलक्ष्मी सर्वाङ्गे सौम्यलक्ष्मी वैभविजयता सर्वसाम्राज्यलक्ष्मी त्वाय कल्याण निभये निभयेभ्यः श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् The moment slide, bro. Speed up. Sir, please, sir. Sir, please, sir. Okay. Narrow.